तामभिवर्धताम् विश्वगुरुरिति मानितं सज्जगति सकले शोभताम् विश्वगुरुरिति मानितं सज्जगति सकले शोभताम् धवलचरितं स्फटिकविमलं राष्ट्रमिदमतिविस्तृतम् इतस्तुत्था तप्तगङ्गा जगदपावयदनुदिनम् यो हि विज्ञानादिविविधज्ञानदक्षो गुरुरभूत् एष देशस्तूयतां निध्यायतां पुनरर्चताम् प्रबुद्धात्मन् गाय गीतं राष्ट्रभक्तिनिबोधकम् मोहमाया जालतन्तुन् सिन्धिसुज्ञानासिना क्रोधकामन्मत्सरादीन् मद्वयत्वं निर्दयम् आत्मबलमासाद्य दृढतामेत्ययहि निरन्तरम् मातृभूसमुपास्यतां सा संस्कृता गीसेव्यताम् मातृभूसमुपास्यतां सा संस्कृता गीसेव्यताम् प्रबुद्धात्मन् गाय गीतं राष्ट्रभक्तिनिबोधकम् सर्वलोकहितैषिता समचित्तता भवतो भवेत् अन्तरायं ध्वंसयन्त्वं दुर्बलं सञ्चिनुमहत् धर्मनिष्ठः कर्मनिरतौ जनहितं कुरु सन्ततम् परहितं सञ्चिन्त्यतं ननु दीनजनता सेव्यताम् परहितं सञ्चिन्त्यतां ननु दीनजनता सेव्यताम् प्रबुद्धात्मन् गाय गीतं राष्ट्रभक्तिनिबोधकम् श्रावयन् जागरय लोकं निश्चलं जडतावृतम् राष्ट्रमेतद् राजतं संवर्धतामभिवर्धताम् विश्वगुरुरिति मानितं सज्जगति सकले शोभताम् विश्वगुरुरिति मानितं सज्जगति सकले शोभताम् विश्वगुरुरिति मानितं सज्जगति सकले शोभताम् राष्ट्रस्य संस्कृतेः जननी अस्ति। यत्र यत्र संस्कृते हानि भवति तत्र भारत राष्ट्रस्य हानि भवति। भवन्तः एतस्मिन् विषये सर्वे जानन्ति एव। प्रतिदिनम् एतस्य श्रवणं भवन्तः कृतवन्तः सन्ति। तत्र कक्षासु अपि एतस्मिन् विषये चर्चा आगच्छति। अस्माकं एषा एव भाषा तत्र अस्माकं परमवैभवत्वस्य अपि साक्षिणी अस्ति। एषा एव भाषा जानाति तत्र ऋग्वेदे या तत्र विज्ञान सिद्धान्ताः सन्ति ये विज्ञान सिद्धान्ताः सन्ति तस्य मूलं तत्र संस्कृत भाषायामेव अस्ति। वयमेव वदामः वयं शून्यस्य आविष्कारकर्ता कः? आर्यभट्टः नास्ति। आर्यभट्टात् अपि पूर्वं तत्र ऋग्वेदं पठतु तत्र मन्त्रमेव अस्ति शून्यश्च मे एकश्च मे पुनः एतादृश विषम संख्यायाः पुनः समसंख्यायाः तत्र वर्णनम् अस्ति। वयं ख्यातः आसन्। अद्य राष्ट्रस्य अवनति अनन्तरं स्वतन्त्र